एकैश्वर्यस्थितोऽपि प्रणत बहुफले यस्वयं कृत्तिवासाः कान्ता सम्मिश्रदेहोऽपि अविषयमनसां यः परस्ताद्यतीनाम् अष्टाभिर्यस्य कृत्स्नं जगदपि तनुभिर्बिभ्रतो नाभिमानः सन्मार्गालोकनाय व्यपनयतु सवस्तामसीं वृत्तिमीशः। एतावत्पर्यन्तं चतुर्षु अंकेषु वयं राज्ञः अग्निमित्रस्य मालविकायाम् अनुरागं तत्र मध्ये आगतान् विघ्नान् तेषां परिहारं च अद्राक्ष्म। किन्तु कथायां मालविका नाम का, सा कथम् अत्र देव्याः धारिण्याः आश्रये आगता, तस्याः पूर्वकथा का, परिव्राजिका का वर्तते कौण्डितकौशिकी, सा कथम् अत्र आगता, अनयोः परस्पर सम्बन्धः कः इत्यादिकं किमपि न ज्ञातम्। कथा संविधाने चतुरः कालिदासः अन्तिमे अंके पंचमे अंके एतेषां सर्वेषामपि विषयाणाम् अनावरणं करोति। अतः अस्मिन् अंके पुनः धारिण्याः अनुमत्या अग्निमित्रः कथं मालविकां लभते पत्नीत्वेन, कथम् इरावत्याः अपि दोषः न भवति, अग्निमित्रस्य राजकीय स्थितिः का, तस्य पिता पुष्यमित्रः, किन्तु पुष्यमित्रः अग्निमित्रस्य सेनापतिः बभूव। पुत्रे राज्यभारं विन्यस्य स्वयं सेनापतिः। अग्निमित्रस्य पुत्रः वसुमित्रः, सः इदानीं किं कार्यं करोति, धारिण्याः पुत्रः वसुमित्रः इति सर्वमपि पंचमे अंके स्पष्टीभवति। अतः एतम् अंकम् इदानीं पश्यामः। तत्र आदौ प्रवेशके उद्यानपालिका विचारान् प्रतिपादयति। उपक्षिप्तो मया कृतसत्कारविधिः तपनीयाशोकस्य वेदिका बन्धः इति आरम्भः। तत्र उद्याने अशोकवृक्षः आसीत्, तपनीयाशोकवृक्षः। तस्य दोहदं कृतवती मालविका। इदानीं तस्मिन् अशोकवृक्षे पुष्पाणि समृद्धतया आगतानि। अतः राज्ञ्याः धारिण्याः आनन्दः भवति। तत्र अशोकवृक्षस्य समीपे अलङ्कारः कर्तव्यः। तानि पुष्पाणि द्रष्टुं स्वयं धारिणी आगमिष्यति। स्वेन साकम् अग्निमित्रमपि तत्र आनयति, आह्वानेन आनयति इति समाचारः। अतः तद्वदति, यावत् अनुष्ठितनियोगम् आत्मानं देव्यै निवेदयामि। अहो,
दैवस्य अनुकंपनीया मालविका तस्यां तथा चंडी देवी तस्याः महान् कोपः जातः अस्याः विषये तैव कारागृहे निक्षिप्तवती तादृशी देवी अनेन अशोककुसुम वृत्तान्तेन प्रसाद सुमुखी भविष्यति पुत्रेण खलु देवी भवेत् तत्र अहो एषः देव्याः परिजनाभ्यन्तरः किमपि जतुमुद्रा लाञ्छितां मञ्जूषां गृहीत्वा चतुश्शालातः कुब्जः सारसकः निष्क्रामति सः हस्ताभ्यां मञ्जूषां गृहीत्वा तत्र आगच्छति अतः तमेव पृष्ट्वा देव्याः स्थितिः कुत्र वर्तते सा देवी क्व वर्तते इति ज्ञात्वा अहं तस्यै अशोककुसुम शोभां वर्णयिष्यामि इति सा चिन्तयति पृच्छामि तावदेव सा पृच्छति तं सारसका कुत्र प्रस्थितोऽसि मधुकरिके विद्यापारगाणां ब्राह्मणानां नित्यदक्षिणा दातव्या तामद्य पुरोहितस्य हस्तं प्रापयिष्यामि तत्र मगधराज्ये तादृशप्रान्ते ऐतिहासिकी घटना का जाता इति चेत् मौर्यवंशस्य राजानः बुद्धमतानुयायिनः अतः सर्वत्र तत्र यज्ञयागादिकं विरतम् आसीत् मौर्यवंश नृपालान् दूरीकृत्य शृङ्गवंशस्य पुष्यमित्रः तत्र राज्यं चकार पुष्यमित्रः वैदिकमत अभिमानी अतः तस्य काले वेदानुयायिनः ये यज्ञाः ते सर्वे पुनः इति वास्तविकस्थितिः पुष्यमित्रः सेनापतिः भूत्वा पुत्राय अग्निमित्राय राज्यभार अधिकारं समर्प्य स्वयं अश्वमेधयागे प्रवृत्तः अश्वमेधयागे तत्र धारिण्याः पुत्रः वसुमित्रः अश्वस्य रक्षायै स्वयं गतः अयं तरुणः वसुमित्रः अतः तादृशसन्दर्भे सर्वेषां क्षेमं भवतु इति दृष्ट्या प्रतिदिनं वेदविभ्यः ब्राह्मणेभ्यः धारिणी दक्षिणां ददाति स्म तादृशदक्षिणाम् अहं नयामि मञ्जूषिकायां ब्राह्मणेभ्यः दातुं पुरोहितस्य हस्तं प्रापयिष्यामि पुरोहितः सर्वेभ्यः योग्येभ्यः वेदविद्यावृत्तेभ्यः ब्राह्मणेभ्यः ददाति इति कथा यतः प्रभृति तामद्य पुरोहितस्य हस्तं प्रापयिष्यामि किन्निमित्तम् इति उद्यानपालिका पृच्छति यतः प्रभृति सेनापति यज्ञतुरंग रक्षणे नियुक्तो भर्तृदारको वसुमित्रः भर्तृदारकः राजपुत्रः राजपुत्रः वसुमित्रः यज्ञस्य यः अश्वः यज्ञीयः अश्वः तस्य रक्षणे नियुक्तः तस्य योगक्षेमं भवतु इति दृष्ट्या ब्राह्मणेभ्यः प्रतिदिनं दक्षिणा दीयते वसुमित्रः ततः प्रभृति तस्य आयुर्निमित्तं तस्य दीर्घायुष्यं भवतु कापि हानिः मा भूदिति निष्कशतसुवर्णपरिमाणां दक्षिणां देवी दक्षिणीयैः परिग्राहयति
दक्षिणीयः इति शब्दः प्रयुक्तः। दक्षिणां यः अर्हति सः दक्षिणीयः। ये योग्याः दक्षिणां स्वीकर्तुं तादृशेभ्यः ब्राह्मणेभ्यः एतत् दीयते। युज्यते अतः कुत्र देवी किं वा अनुतिष्ठति, त्वया यत् क्रियते तत् युज्यते। इदानीं देवी क्व आस्ते क्व उपविष्टा इति पृच्छति। मङ्गलगृहे आसनस्था भूत्वा विदर्भविषयात् भ्रात्रा वीरसेनेन प्रेषितं लेखं लेखकदीभिः वाच्यमानं शृणोति। अस्याः धारिण्याः भ्राता वीरसेनः, सः वीरसेनः अग्निमित्रस्य एकः सेनापतिः। तत्र प्रान्तपाले सः रक्षां करोति। धारिण्याः भ्राता। एवञ्च तेन वीरसेनेन लेखः प्रेषितः, तत्र का स्थितिः जाता इति। तं लेखं वाच्यमानं शृणोति इयं धारिणी। कः पुनः विदर्भराजवृत्तान्तः? तत्र विदर्भराजस्य निग्रहाय वीरसेनः प्रेषितः इति प्रथमाङ्के तत् कथितं। वीरसेन प्रमुखं दण्डचक्रम् आज्ञापय इति उक्तवान् अग्निमित्रः। तत्र वृत्तान्तः कः? वशीकृतः किल वीरसेन प्रमुखैः भर्तुः विजयदण्डैः विदर्भनाथः। तत्र विदर्भाधिपतिः इदानीं वीरसेनेन वशीकृतः सेनया। मोचितो अस्य दायादो माधवसेनः। अस्य दायादः माधवसेनः। माधवसेनं विमुञ्चति यदि मम शालं यदि विमुच्यते मोक्ता माधवसेनः ततोपि मया बन्धनात् सद्यः इति पूर्वमुक्तं अङ्के। अतः तथा सः माधवसेनः मोचितः। तेन महासाराणि रत्नानि वाहनानि शिल्पकारिका भूयिष्ठं परिजनञ्च उपायनीकृत्य भर्तुः सकाशं प्रेषितो दूतः। सः माधवसेनः बन्धनान् मोचितः। अतः कृतज्ञतां निवेदयितुं सर्वम् उपायनं प्रेषितवान्। तादृश उपायने किं किमस्ति? महासाराणि रत्नानि, वाहनानि, अश्वादीनि वाहनानि, शिल्पकारिका भूयिष्ठं परिजनञ्च। तत्र परिजनः प्रेषितः। तस्मिन् परिजने काश्चन शिल्पकारिका, शिल्पं नाम आर्ट्, शिल्पकारिकाः, कलाविदः, तादृश्यः अपि प्रेषिताः। गच्छ अनुतिष्ठ आत्मनियोगम् अहमपि देवी प्रेक्षिष्ये इति उद्यानपालिका तथा वदति। ततः प्रतिहारी वदति आज्ञप्तास्मि अशोकसत्कारव्यापृतया देव्या विज्ञापय आर्यपुत्रम् इच्छामि आर्यपुत्रेण सह अशोकवृक्षस्य प्रसूनलक्ष्मीं प्रत्यक्षीकर्तुम्। प्रसूनं नाम कुसुमं, पुष्पं। प्रसूनलक्ष्मी इदानीं तत्र दृष्टा इव भासते। अतः तां प्रत्यक्षीकर्तुम् इच्छामि आर्यपुत्रेण सह। अतः आर्यपुत्रमपि आनयामि। यावत् धर्मासनगतं देवं प्रतिपालयामि। राजा यदा धर्मनिर्णयार्थम् उपविशति तस्य आसनस्य नाम धर्मासनं। सिंहासनम् इति वर्तते खलु, तथा धर्मासनम् इति भवति। यत्र जनानां विवादः भवति धर्मस्य विषये
तत् परिहर्तुं यदा राजा उपविशति तत् स्थानं धर्मासनम्। इदानीं धर्मासने उपविष्टः अग्निमित्रः प्रतिदिनमपि एतादृशविवादान् परिहर्तुं सः अतः धर्मासनगतं देवं प्रतिपालयामि। तस्य कार्यं यावत्पर्यन्तं समाप्तं भवति तावत्पर्यन्तं प्रतिपालनं कर्तव्यं। वेटिङ्ग् इति प्रतिपालनं, तस्मात् प्रतिपालयामि। तदा वैतालिकौ द्वौ तत्र आगच्छतः। वैतालिकः नाम राज्ञः प्रशंसां कर्तुं स्वयं श्लोकान् रचयित्वा यः गायति सः वैतालिकः। तादृशौ द्वौ वैतालिकौ तत्र आगतौ। तौ राजानं स्तुतः, राज्ञः स्तुतिं कुरुतः। वैतालिकः विजयतां देवः दिष्ट्या दण्डैरेव रिपुशिरस्सु वर्तते देवः। रिपूणां शत्रूणां शिरस्सु देवः वर्तते। तान् सर्वान् अतिक्रम्य उन्नतः त्वं वर्तसे इति। परभृतकलव्याहारेषु त्वमत्तरतिर्मधुं नयसि विदिशातीरोद्यानेषु अनङ्ग इवाङ्गवान् विजयकरिणाम् आलानत्वं गतैः प्रबलस्य ते वरद वरदारोधो वृक्षैः सहावनतो रिपुः। परभृतः कोकिलः, वनप्रियः परभृतः कोकिलः पिकैत्यपि। परभृतः, परभृतानां कलाः ये व्याहाराः, यानि कूजनानि, कूजनशब्दानि श्रोतुं मधुराणि, तानि कलानि इति उच्यन्ते। कलव्याहारेषु त्वमहत्तरतिः मधुं नयसि। मधुशब्दस्य चैत्रमासः इत्यर्थः। माधवशब्दस्य वैशाखमासः। मधुमाधवौ वसंत ऋतोः द्वौ मासौ। मधुं नयसि, चैत्रमासं नयसि। विदिशा तीरोद्यानेषु, विदिशा इति अग्निमित्रस्य राजधान्याः नाम, तस्याः नगर्याः नाम विदिशा। इदानीमपि वर्तते। दिल्लीं प्रति यदा गच्छामः तदा मार्गे विदिशा इति नगरी अद्यापि वर्तते। विदिशा तीर उद्यानेषु अनङ्ग इव अङ्गवान्। अनङ्गः मन्मथः। मन्मथस्य शरीरं नास्ति, शिवेन दग्धं। तथापि त्वं सशरीरः मन्मथ इव दृश्यसे। अनङ्ग इव अङ्गवान् तीरोद्यानेषु। विजयकरिणाम् आलान् त्वं गतैः प्रबलस्यते। त्वं प्रबलः। तव विजयकरिणां, विजयगजानां तत्रत्याः वृक्षाः आलानत्वं गताः। आलानं नाम गजबन्धनस्तम्भः। गजान् बद्धुं स्तम्भः भवति, तस्य आलानम् इति नाम। अत्र उद्याने ये वृक्षाः महान्तः त एव आलानत्वं गताः। किन्तु ते गजाः बलेन तान् वृक्षान् नमयन्ति। वरदा रोधो वृक्षैः। वरदा इति नदी, नद्याः रोधः तटं, नदी तटं। तत्र ये वृक्षाः सन्ति ते सर्वे इदानीम् एतैः गजैः नम्रीकृताः। तैः सह तव रिपवः अपि नम्राः जाताः। वरदा रोधो वृक्षैः सह अवनतः रिपुः। अत्र सहोक्तिर्नाम अलङ्कारः। एतैः सह अन्यः अपि एव भूत् इति समानकार्यं तत्र वर्तते। सहोक्तिः स्यात्
भासते जनरञ्जनः भवति सः भावः। द्वितीयः वैतालिकः वदति विरचितपदं वीरप्रीत्या सुरोपम सूरिभिः चरितम् उभयोर्मध्ये कृत्य स्थितं कृतकैशिकान् तव हृतवतो दण्डानीकैर्विदर्भपते श्रियम् परिघगुरुभिः दोर्भिः विष्णोः प्रसह्य च रुक्मिणीम् उभयोः चरितम्। इदानीं कृतकैशिकैः तत्र ये याः प्रजाः वर्तन्ते तस्मिन् देशे तासां प्रजानां कृतकैशिकाः इति नाम। तान् प्रति द्वयं विरचितपदं सूरिभिः चरितं द्वयं वर्तते, द्वयोः वर्तते। प्रथमं तव अग्निमित्रस्य तव किमर्थं दण्डानीकैः विदर्भपतेः श्रियं कृतवतः। विदर्भराजस्य या राजलक्ष्मीः आसीत् तां राजलक्ष्मी त्वं कृतवान्, अतः तव चरितम् एकम्। द्वितीयं चरितं चतुर्भुजस्य विष्णोः रुक्मिणीं हृतवतः। सापि वैदर्भी, विदर्भदेशस्य राजकुमारी रुक्मिणी। कृष्णः तत्र गत्वा रुक्मिणीं जहार खलु। परिघगुरुभिः दोर्भिः किमर्थं बहुवचनं प्रयुक्ते? विष्णोः चत्वारः भुजाः, अतः दोर्भिः। परिघगुरुभिः दोर्भिः विष्णोः प्रसह्य च रुक्मिणीं कृतवतः चरितम् इदानीं गीयते। एष जयशब्दसूचितप्रस्थानः भर्ता इति एव आगच्छति। धर्मासनकार्याणि पूरयित्वा यदा राजा निर्गच्छति तदा वैतालिकौ तस्य स्तुतिं कुरुतः, अतः इति एव आगच्छति। अहमपि तावदस्य प्रमुखात् अपसृत्य एतन् मुखालिन्द तोरणं समाश्रिता भवामि। यदा राजा आगच्छति तदा दूरस्थात् न स्थातव्यम्, अतः दूरे स्थित्वा अलिन्दे स्थित्वा, कन्नडभाषायां जरुली इति कथ्यते, तत् अलिन्दं। तत्र स्थित्वा अहं प्रतिपादयामि, समाश्रिता भवामि। ततः राजा वदति, भविष्यति सवयस्यः राजा, वयस्यः विदूषकः। राजा वदति कान्तां विचिन्त्य सुलभेतर संप्रयोगां श्रुत्वा विदर्भपतिम् आनमितं बलैश्च धाराभिरातपैव अभिहतं सरोजं दुःखायते च हृदयं सुखमश्नुते च। तत्र राज्ञः चिन्ता किमर्थं? मालविका सुखेतर संप्रयोग, सुखेतर दुःखम् इति तां प्राप्तुम् अतीव कष्टं वर्तते धारिण्याः कोपात्। तामेकदा विचारयति, किन्तु तस्मिन्नेव क्षणे विदर्भदेशे वीरसेनः सेनापतिः जयं प्राप्तवान्, विदर्भदेशः वशीकृतः इति सन्तोषकरी वार्ता। एकत्र चिन्ता, अन्यत्र सन्तोषकरी। अतः वदति यथा कमलपुष्पम् आतपे, सूर्यस्य आतपे कष्टम् अनुभवति, आतपः अतीव अधिकः, किन्तु तस्मिन्नेव दिने धाराः पतन्ति आकाशात्, मेघस्य धाराः पतन्ति। अतः किञ्चित् सुखं किञ्चित् दुःखं युगपत् भवति एकस्मिन्नेव काले। धाराभिः आतपे इव अभिहतं सरोजं
दुःखायते च हृदयं सुखमश्नुते च। विदूषकः वदति यथा अहं प्रेक्षे तथा एकान्तसुखितो भवान् भविष्यति। तव सुखस्य मध्ये दुःखं वर्तते इति भवान् वदति, किन्तु पूर्णतया सुखमेव ते भविष्यति इति अहं चिन्तयामि इति विदूषकः। कथमिव मालविका दुर्लभा, कथं मम सर्वथा एकान्तसुखं कथं सम्भवति? विदूषकः वदति अद्य किल देव्या एवं पंडितकौशिकी भणिता। देव्या कारिण्या पंडितकौशिकी सन्यासिनी एवं भणिता। किमिति भणिता? भगवती यत्त्वं प्रसाधन गर्वं वहसि तद्दर्शय मालविकायाः शरीरे वैदर्भ विवाह नेपथ्यम्। सा धारिणी उक्तवती, हे पंडितकौशिकी, त्वं गर्वं वहसि, विवाह नेपथ्यस्य रचनायां मम समाना अन्या कापि नास्ति, अहं तत्रैव निपुणा इति। तादृशं गर्वम् इदानीं दर्शय मालविकायां। मालविकायां विदग्धदेश अनुगुण विवाह नेपथ्यं त्वं रचय इति उक्तवती। तत् किमर्थं? राज्ञे मालविकाम् अर्पयितुम्। अतः तव एकान्तसुखं भविष्यति, चिन्ता न भविष्यति। तया पंडितकौशिक्या सविशेष अलङ्कृता मालविका। तस्याः विवाह नेपथ्य अलङ्करणम् अतीव कौशलेन अनया सन्यासिन्या कृतम्। तत्र भवती कदाचित् पूरयेत् भवतोपि मुहूर्तम्। तत्र भवती धारिणी किमर्थम् एतत् सर्वं करोति? तस्याः विवाह अलङ्करणं किमर्थं करोति? विवाहं कारयतु। तव तस्याम् अनुरागः वर्तते इति सा जानाति। अतः विवाह नेपथ्यालङ्कारं कृत्वा सा आनयति, तव अभिलाषं पूरयिष्यति। सखे मदपेक्षानुवृत्त्या निवृत्तेर्ष्यया धारिण्याः पूर्वचरितैः सम्भाव्यत एव। सर्वदा धारिणी मम अपेक्षाम् अनुसरति, यद्यपि रोषवती तथापि मम अपेक्षाम् अनुसरति। अतः पूर्वमपि एवं कृतं तया, अतः इदानीमपि एतत् सम्भाव्यते, इदं सम्भवम् इत्येव अहं चिन्तयामि। प्रतिहारी आगच्छति। जेतु भर्ता देवी विज्ञापयति तपनी अशोकस्य कुसुम सौभाग्यदर्शनेन मम आरम्भः सफलीक्रियताम् इति। मया तु प्रयत्नः कृतः अशोकवृक्षस्य पुष्पधारणे। मम प्रयत्नस्य साफल्यं भवान् अपि आगत्य योजनाभ्यां दृष्ट्वा सफलीकरोतु। ननु तत्रैव देवी तिष्ठति अशोकवृक्षस्य समीपे। अथ किम्? यथार्ह सम्मान सुखितम् अंतःपुरं विसृज्य मालविकापुरोगेण आत्मनः परिगणेन सह देवं प्रतिपादयति। तत्र सर्वमपि अंतःपुरं यथार्ह सम्मानेन, यस्य यत् योग्यं तत् तस्मै दातव्यम्। सम्माननं सर्वेषां समानतया न कर्तव्यं। यस्य यद् योग्यं, यस्य स्थानस्य तथा यथार्ह सम्मानन सुखितम् अंतःपुरं विसृज्य मालविकापुरोगेण आत्मनः परिजनेन सह आगत्य स्थिता देवी देवं प्रतिपालयति। दोषेण पश्यति विदूषकः। जैसे में गच्छाग्रतः एतु देवः वो वयस्या किंचित् परिवृत्त यौवन इव वसन्तः प्रमदवने लक्ष्यते। वसंत ऋतुः परिवृत्त यौवन इव सः अपि शोभते।
एवं यथा भवान् अग्रे विकीर्णपुरवकफल जालक विद्यमान सहकारं परिणामाभिमुखं ऋतोः उत्सुकयति यौवनं चेतः तस्य वसन्तत्वोः यौवनकाले एव प्रतिभाति तथा सर्वत्र पुष्पाणि सर्वत्र फलानि तथा प्रतिभाति तादृशं यौवनं मम चेतः अपि उत्सुकयति उत्सुकवत् करोति अयं सः दत्तनेपथ्यैव कुसुमस्तबकैः तपनीय अशोकः पश्य पश्य अयं तपनीय अशोकः सुवर्णाशोकः तावद्भिः कुसुमैः दत्तनेपथ्यैव नेपथ्ये किं कुर्वन्ति घटानाम् अलङ्कारं कुर्वन्ति मेकअप इति तथा अस्य वृक्षस्य नेपथ्य अलङ्करणं कृतम् इव प्रतिभाति अवलोकयतु भवान् स्थाने खलु प्रसवमन्थरः अयम् अशोकः प्रथमं पुष्पाणि न दर्शितवान् मालविकायाः पादाघातात् अनन्तरं दर्शितम् एतद् अतीव उचितं जातम् यदिदानीम् अनन्यसाधारणीं शोभां पश्य सर्वाशोकतरूणां प्रथमं सूचित वसन्त विभवानां निर्वृत्त दोहदेस्मिन् संक्रान्तानीव पुष्पाणि तस्मिन् उद्याने बहवः अशोकवृक्षाः सन्ति पुष्पितानां सर्वेषामपि सौन्दर्यम् एकीकृत्य लब्धवान् इव अयम् अशोकः इदानीं शोभते तथा भोः विश्रब्धो भव निश्चिन्तो भव अस्मासु सन्निहितेषु धारिणी पार्श्वपरिवर्तिनीं मालविकाम् अनुमन्यते तदा वयं तत्र स्मः तदानीं धारिणी पार्श्वपरिवर्तिनीं मालविकां नूनम् अनुमन्यते तस्यै अनुमतिं ददाति सखे पश्य मामीयमभ्युत्तिष्ठति देवी विनयात् अनुत्थिता प्रियया विस्मृत हस्तकमलया नरेन्द्रलक्ष्म्या वसुमती वा इयं देवी धारिणी विनयात् उत्थिता प्रियया अनुगता प्रियया मालविकया अनुगता कथं दृश्यते विस्मृत हस्तकमलया नरेन्द्रलक्ष्म्या मालविका कथं दृश्यते इति राजलक्ष्मीरिव दृश्यते यदि लक्ष्मीः तर्हि तस्याः हस्ते कमलं भवति खलु अत्र नास्ति इति चेत् सा लक्ष्मीः कमलधारणं विस्मृतवती तद् विस्मृत्य आगता तादृश्या नरेन्द्रलक्ष्म्या अनुगता वसुमती इव वसुमती इति भूमेः नाम तत्र भूदेवी श्रीदेवी इति उभये भवतः खलु तथा अत्र नरेन्द्रलक्ष्म्या अनुगता मालविकया अनुगता वसुमती धरणिः इति कृत्वा वसुमती वा दृश्यते ततः प्रविशति धारिणी मालविका परिव्राजिता युगोत्तरद्वारा जानामि निमित्तं कौतुक मालविका वदति जानामि निमित्तं कौतुकालङ्कारस्य अथापि पिसिनीपत्रगतं सलिलमिव वेपति मे कमलपत्रे यदि जलबिन्दुः भवति सः इतः ततः तथा मम हृदयं वेपते दक्षिणेतरं नयनं च प्रस्फुरति स्त्रीणां वामनयनस्य स्फुरणं मङ्गलकरं पुरुषाणां तु दक्षिणनयनस्य स्फुरणं मङ्गलकरं मम वामनयनं इदानीं स्फुरति विदुषः वदति भो वयस्य विवाहनेपथ्येन सविशेषं खलु शोभते मालविका
पूर्वमेव शोभते इदानीं विवाहनेपथ्यमपि धारयति खलु सविशेषं शोभते पश्याम्येन अनतिलम्बितदुकूलनिवासिनी बहुभिराभरणैः प्रतिभाति मे उडुगणैः उदयोन्मुखचन्द्रिका हत हिमयिरिव चैत्रविभावरी विभावरी नाम रात्रिः चैत्रविभावरी चैत्रमासस्य रात्रिः चन्द्रिकया अन्विता चन्द्रस्य किमर्थमिति चेत् इयं मालविका श्वेतदुकूलं धारयति अतः चन्द्रिकया अन्विता चैत्रविभावरी बहुभिः आभरणैः कथम् उडुगणैः चैत्रविभावर्या उडूनि नक्षत्राणि उडु नाम नक्षत्र नक्षत्रगणैः शोभिता चैत्रविभावरी इव इयं मालविका एतादृशैः आभरणैः शोभते जयतु आर्यपुत्रः इति धारिणी भद्रता भवति विदूषकः आशीर्वादं ददाति पुरीव्राजकः विजयतां देवः भगवती अभिवादये अभिप्रेत सिद्धिरस्तु आर्यपुत्र एष ते अस्माभिः तरुणीजन सहायस्य अशोकः संकेतगृहं कल्पितः अत्र त्वया सह मिलितुम् इदं संकेतगृहम् अशोकवृक्ष एव संकेतस्थानम् इति मया कल्पितम् भोः आराधितोऽसि धारिणी त्वामेवं मन्यते अतः आराधनां प्राप्तवान् इव भासि नायं देव्या भाजनत्वं ननेयः सत्काराणाम् ईदृशानाम् अशोकः यः सावज्ञो माधवश्री नियोगे पुष्पैः शंसति आदरं त्वत्प्रयत्ने अस्य अशोकवृक्षस्य एतादृश गौरवप्रदानं योग्यमेव किमर्थमिति चेत् माधवश्रीनियोगे माधवः वसन्तकालः वसन्तलक्ष्म्याः आज्ञाया सावज्ञा आज्ञा कृता किन्तु न पालयामि किन्तु तव प्रयत्ने सर्वं पुष्पं दर्शयति अतः तव विषये अस्य अशोकवृक्षस्य आदरः अतः अस्मै अशोकवृक्षाय यद् गौरवं प्रापितं तद् युक्तमेव भोः विश्रब्धो भूत्वा त्वं यौवनवतीम् इमां प्रेक्षस्व धारिण्याः प्रशंसा कृता किन्तु इमां यौवनवतीं प्रेक्षस्व काम् इति धारिणी पृच्छति अय्यो वदसि काम् उद्दिश्य वदसि भवती तपनीय अशोकस्य कुसुमशोभां शोभा शब्दः अपि स्त्रीलिङ्गे वर्तते खलु मालविकाम् उद्दिश्य मया न केवलं तपनीय अशोकस्य कुसुमशोभाम् उद्दिश्य उक्तम् राजा वदति मालविकां विलोक्यात्मनः कष्टः खलु सुनिधिवियोगः समीपे वर्तते तथापि वियोगः आवयोः अहं रथाङ्गनामेव प्रिया सहचरीव मे अननुज्ञात संपर्क धारिणी रजनीवनौ यथा अन्ये न शृण्वन्ति आत्मगतं तथा वदति प्रत्यक्षं धारिण्याः समीपे एव वक्तुं शक्यं वा केवलम् आत्मगतम् अहं रथाङ्गनामा इव रथाङ्गनाम चक्रवाकः चक्रवाकः चक्रं रथाङ्गम् अतः रथाङ्गनामा इति तस्य नाम तथा अहं चक्रवाकपक्षी इव इयं प्रिया मालविका मम सहचरी इव चक्रवाकी इव किन्तु यदा अन्धकारः भवति रात्रिः भवति तदा चक्रवाकयोः मेलनं नास्ति
अंधत्वात् रात्रौ पक्षिणाम् आन्त्यम्। इयं धारिणी रात्रिरिव धारिणी रजनी इव तौ भावयति। तदा कंचुकी तत्र आगच्छति। विजयतां देवः अमात्यो विज्ञापयति। विदर्भ विषय उपायने शिल्पकारिके मार्ग परिश्रमात् अलघु शरीरे इति पूर्वं न प्रवेशिते। संप्रति देवोपस्थान योग्ये तदाज्ञां देवो दातुमर्हति। विदर्भदेशात् वीरसेनः माधवसेनः उपायन रूपेण द्वे तरुण्यौ शिल्पकारिके शिल्पे अतीव निपुणे ते द्वे पूर्वं प्रेषिते, किन्तु अतीव दूरप्रयाण शरीरे श्रान्तिः अस्ति। अतः एतावत् पर्यन्तं तव पुरस्तात् न आनीते। इदानीं तयोः विश्रान्तिः दत्ता। अतः ते द्वे सिद्धे, यदि भवान् आज्ञापयति ते अत्र आगच्छतः। आज्ञां देवो दातुमर्हति। प्रवेशयतौ यदा ज्ञापयति देवः इति निष्क्रम्य ताभ्यां सह प्रविशति। इत इतो भवत्यौ। तत्र प्रथमा शिल्पकारिका तथा आगता तरुणी सा वदति, ज्योत्स्निके सखी वदनिके पूर्वमिदं राजकुलं प्रविशन्त्याः प्रसीदति मे कुले। यद्यपि पूर्वम् इदं राजकुलं न दृष्टम्, इदानीमेव प्रवेशः, तथापि मम हृदयम् अतीव प्रसन्नं भवति। किमर्थम् एवं प्रसन्नं भवति न जाने। द्वितीया वदति, ज्योत्स्निके ममापि एवमेव अस्ति खलु लोकप्रवादः। जनाः वदन्ति, जनानां वाक् एवं वर्तते, आगामि सुखं दुःखं वा हृदय समवस्था कथयति। उत्तरतः यदि क्षेमं भविष्यति, यदि सन्तोषः भविष्यति, तत् पूर्वमेव हृदयेन ज्ञायते। हृदयं वदति एवं दुःखमपि अत्र प्रसन्नं भवति हृदयं। अतः किञ्चित् अतीव सुखम् आवयोः भविष्यति। स सत्यः इदानीं भवतु। एवं लोकप्रवादः इति उक्तं, सः सत्यः भवतु। कंचुकी एष देव्या सह देवस्तिष्ठति सुसर्पतां भवत्यौ। धारिण्या सह तद्विग्रहः वर्तते। भवत्यौ द्वे अपि अत्र उपसर्पताम् आगच्छताम्। उभे उपसर्पतः। जयतु भर्ता जयतु भट्टिनी इति वदतः। इतो निशीततम् अत्र उपविशतम्। उपविष्टे कस्यां कलायाम् अभिनीते भवत्यौ। शिल्पकारिके इति श्रूयते, अतः कस्मिंश्चित् शिल्पे युवयोः नैपुण्यं। कस्यां कलायाम्। अर्थः संगीतके अभ्यन्तरे स्वः। संगीतकम् गीतं वाद्यं तथा नृत्यं त्रयं संगीतम् उच्यते। संगीतशब्दस्य पूर्तः इति चेत् एतेषां त्रयाणामपि सङ्गमः। गीतं नृत्यं तथा वाद्यं त्रयं संगीतम् उच्यते। तत्र आवयोः परिणतिः अस्ति, नैपुण्यम् अस्ति। तदा राजा चिन्तयति, द्वे आगते, अतः एका धारिण्या ग्राह्या, अन्या मया ग्राह्या इति। अतः देवी दृश्यताम् अनयोः अन्यतरा। याम् इच्छसि तां भवती गृह्णातु, अन्याम् अहं मम परिजने स्थापयिष्यामि। धारिणी मालविके इतः पश्य, कतरा ते संगीत सहचारिणी रोचते।
धारिणी मालविकां पृच्छति। मालविका सङ्गीतके नृत्ये तत्र निविष्टा खलु। अतः तव सहचारिणी भवितुम् अनयोः का उत्तमा कतरा इष्यते? तदा उभे अपि मालविकां पश्यति। ओहो भर्तृदारिका, जयतु जयतु भर्तृदारिका। विदर्भदेशात् ते आगताः। इयं मालविका विदर्भदेशस्य राजकुमारी। ते ताम् अभिजानीतः। ज्ञात्वा वदतः अहो भर्तृदारिका, जयतु जयतु भर्तृदारिका। प्रणम्य तया सह बाष्पं वितरति। सर्वेपि सविस्मयं पश्यन्ति। के भवत्यौ, का वा इयं? कथम् एवं भर्तृदारिका इति वदतः? का इयम्? उभे वदतः भर्तः एषा अस्माकं भर्तृदारिका, एषा अस्माकं राजकुमारी। कथमिव? शृणोतु भर्ता, यः सः भर्त्रा विजयदण्डैः विदर्भनाथं वशीकृत्य बन्धनान् मोचितः कुमारो माधवसेनो नाम, तस्य इयं गनीयसी भगिनी मालविका नाम। तत्र विदर्भ राजेन माधवसेनः बद्धः, कारागृहे निक्षिप्तः। तस्य माधवसेनस्य, अस्माकं भर्तुः माधवसेनस्य इयं गनीयसी भगिनी मालविका नाम। तदानीं धारिणी आश्चर्यचकिता, कथं राजधारिका इयं राजकुमारी वा? चन्दनं खलु मया पादुकोपयोगेन दूषिता। चन्दनं वस्तुतः मुखे अर्पणीयं, वक्षसे अर्पणीयं, किन्तु पादुकायाम् अर्पितं तत् मया। इयं राजकुमारी इति पूर्वं न ज्ञातम्, अतः अयं दोषः कृतः। अथ अत्र भवति कथम् इत्थं भूता? इयं राजकुमारी चेत् कथम् अत्र केवलं सेविकारूपेण आगता, कथञ्चित् अत्र आगता, अस्माभिः न गौरवेण दृष्टा, कथमिदम्? शृणोतु भर्ता, दायादवशङ्गते अस्माकं भर्तृदारके माधवसेने तस्य अमात्येन आर्यसुमतिना अस्मादृशं परिजनम् उज्झित्वा गूढम् आनीता एषा। यदा माधवसेनः दायादानं वशङ्गतः तदा सुमतिः, सुमतिर्नाम मन्त्री, सः सुमतिः परिजनं सर्वं विहाय इमां मालविकां नीत्वा प्रस्थितः, उज्झित्वा गूढम् आनीता एषा, रहस्यरूपेण आनीता। श्रुतपूर्वम् अयैतत्। ततस्ततः किमभूत् इति राजा पृच्छति। भर्तः अतः परं न जानामि, एतावत्पर्यन्तम् अस्माभिः ज्ञातं। सुमतिः मालविकां नीतवान्, गूढं नीतवान् इति तावत् ज्ञातं। तदनन्तरं सा कथं विदिशानगरम् आगत्य धारिण्याः परिजनत्वेन स्थिता इति वयं न जानीमः। तदा परिव्राजिका वदति, अतः परम् अहं मन्दभागिनी करिष्यामि। परस्तात् कथा मया ज्ञायते, अहं वदिष्यामि। का कथा? तो एवं यदा परिव्राजिका वदति तदा ते द्वे शिल्पकारिके। अस्याः कण्ठः परिचितः, कण्ठध्वनिः परिचितः। भर्तृदारिके आर्यकौशिक्याः इव स्वरसंयोगः नूनं सैव। मालविका, अत किम्?
सत्यमेव तत् यतिद्वेषधारिणी आदि कौशिकी दुःखेन विभाव्य तस्याः वेषः अन्यः जातः इदानीं यतिवेषं धारयति अतः शीघ्रं न ज्ञाता कष्टेन सा ज्ञायते भगवती वस्ते स्वस्ति भवतीभ्यां कथम् आप्तवर्गोऽयं भगवत्याः कौशिक्याः इमे द्वे आप्तवर्गे भवतः किं पूर्वमेव परिचिते वा एवमेतत् तेन हि कथयतु भगवती अत्र भवत्याः वृत्तान्तावशेषम् श्रूयतां तावत् माधवसेन सचिवं मम अग्रजं सुमतिम् अवगच्छ सः सुमतिः मन्त्री माधवसेनस्य मन्त्री यः गूढं मालविकाम् आनीतवान् तं मम अग्रजम् अवगच्छ ज्येष्ठभ्रातरम् अवगच्छ उपलक्षितः ततस्ततः सः इमां तथागतभ्रातृकां कारागृहे क्षिप्तभ्रातृकां मया सार्धम् अपवाह्य सुमतिः भवत्सम्बन्धापेक्षया अग्निमित्रस्य समीपं एताम् आनेष्यामि इयं विदर्भराजकुमारी माधवसेनस्य कनीयसी भगिनी तां त्वं स्वीकुरु इति अग्निमित्राय अर्पयितुं सः आनीतवान् सम्बन्धापेक्षया पथिकसार्थं विदिशागामिनम् अनुप्रविष्टः तत्र तस्य सहायकार्ताः न सन्ति अतः कश्चित् पथिकसार्थः आसीत् सार्थः यदा वणिजां समूहः गच्छति सः सार्थः इति पथिकसार्थः आगच्छति स्म तत्र प्रविष्टः अयं गूढं प्रविष्टः अन्यथा शत्रवः आक्रामेयुः विदिशागामिनम् अनुप्रविष्टः ततस्ततः स च अटव्यन्तरे निविष्टो गताध्वा वणिगणः सः वणिगणः सार्थे विद्यमानाः वणिजाः ते सर्वेपि गताध्वा तत्र मार्गभ्रष्टाः अतः अटव्यन्तरे प्रविष्टः अटव्याम् अरण्ये प्रविष्टः ततस्ततः ततः तूणीरपट्टपरिणद्धभुजान्तरालम् आपार्ष्णिलम्बि शिखिबर्ह कलापधारी कोदण्डपाणि निनदत् प्रतिरोधकानाम् आपात दुष्प्रसहम् आविरभूत् तत्र तस्मिन् अरण्ये अरण्यचोराणाम् आटविकानां सैन्यं पुरस्तादागतम् एषः विदिशानगरम् आगन्तुम् इच्छति स्म सुमतिः मालविकया सह किन्तु मध्ये आटविकानां चोराणां सैन्यमेव पुरस्तात् आगतम् तस्य सैन्यस्य वर्णनं तूणीरपट्टपरिणद्धभुजान्तरालम् बाणानां संग्रहाय तूणीरम् इति वर्तते तद्वर्तते आपार्ष्णिलम्बि शिखिबर्ह कलापधारी शिखिनः मयूराः मयूरबर्हमेव कलापत्वेन धारयन्ति स्म ते चोराः कोदण्डपाणि निनदत् प्रतिरोधकानाम् आपात दुष्प्रसहम् तत् सोढुमेव न शक्यते तादृशम् अनेकं सैन्यं प्रादुरभवत् आविरभूत् भवत् मालविका भयं रूपयति सा तत्र आसीत् खलु तद् दृष्टवती खलु तत्सर्वं स्मृत्वा सा वेपते कम्पते भवती मा बिभेहि अतिक्रान्तं खलु तत्र भवती कथयति पूर्ववृत्तमेतत् इदानीं तथा नास्ति ततस्ततः ततो मुहूर्तं बद्धयुद्धास्ते
पराङ्खीकृताः सार्थवाः योद्धारः तस्करैः तैः चोरैः सार्थस्य ये केचन योधाः आसन् ते सर्वे पराभूताः पराभाविताः ततस्ततः इतः परं कष्टतरं श्रोतव्यम् ततः सः मत्सोदर्यः सुमतिः इमां परीप्सुर्दुर्जाते पराभिभव कातरां भर्तृप्रियः प्रियैर्भर्तुः आनृण्यम् असुभिर्गतः इमां मालविकां रक्षितुम् इच्छुः स्वयं युयुधे युद्धं कृतवान् भर्तृप्रियः भर्तुः प्रियैः असुभिः प्राणैः आनृण्यं कृतः स्व ऋणं निर्यातितवान् स्व प्राणानेव दत्त्वा ऋणं निर्यातितवान् हतः सुमतिः इति एका शिल्पकारिका वर्तते ततः खलु इयं भर्तृतारिकायाः समवस्था अत एव अस्माकं राजकुमार्याः एतादृशी स्थितिः सः पृथक् खलु परिव्राजिका बाष्पं विसृजति भगवती तनुभृताम् ईदृशी लोकयात्रा न शोच्यस्तत्र भवान् सफलीकृत भर्तृपिण्डः भर्त्रा यत् पिण्डं दत्तं तत् सफलीकृतं तेन स्व प्राण अर्पणेन अतः तद्विषये शोकः न कर्तव्यः ततः कथा का जाता ततो मोहम् उपगता अहं यावत् संज्ञां लभे तावदियं दुर्लभदर्शना संवृत्ता तस्मिन् कोलाहले अहं मूर्छां गता परिव्राजिका तदानीं सा परिव्राजिका नासीत् सा पंडितकौशिकी मूर्छां गता सा तदानीमेव विधवा आसीत् सा मूर्छां गता ततः यदा संज्ञां लभते तदा मालविका नास्ति अरण्ये मालविका नास्ति महत् खलु कृच्छ्रमनुभूतम् ततो भ्रातुः शरीरम् अग्निसात् कृत्वा अस्याः पंडितकौशिक्याः भ्राता सुमतिः तत्र खलु अतः तस्य शरीरम् अग्निसात् कृत्वा पुनर्नवीकृत वैदव्य दुःखा मृत्युः मरणवेलायां दुःखं तादृशमासीत् इदानीम् अग्रजस्यापि मरणं तद्दुःखं पुनर्नवीकृत वैदव्य दुःखा दुःखया मया त्वदीयं देशम् अवतीर्य विदिशा देशम् अवतीर्य इमे काषाये गृहीते अहं सन्यासिनी युक्तः सज्जनस्य एष पन्थः तादृशसन्यासग्रहणं तस्याम् अवस्थायां युज्यते ततस्ततः सेयं मालविका आटविकेभ्यः वीरसेनं प्राप्त वीरसेनः अग्निमित्रस्य सेनापतिः तत्र आगतवान् तत्र आटविकान् चोरान् निर्जित्य इयं मालविका वीरसेनाच्च देवीं गता वीरसेनः न जानाति इयं मालविका राजकुमारी कापि तरुणी वर्तते इति कृत्वा ताम् आनीय धारिण्याः आश्रये दत्तवान् देवी गृहे लब्धप्रवेशया मया च तदनन्तरं तत्र सा सन्यासिनी तत्र आगता मया च पुनः दृष्टा अत्र अग्निमित्रस्य राजसौधे धारिण्याः आश्रये वर्तते इति मयापि सा दृष्टा इति एतदवसानं कथायाः एतावती कथा
किं नु खलु साम्प्रतं भर्ता भणति इति मालविका चिन्तयति। मम कथां श्रुत्वा एतां कथां श्रुत्वा इदानीं राजा अद्य किं वदति? राजा अहो परिभव उपहार्यो अपायाः भवन्ति तदा परिभवः तिरस्कारः अपि लोके भवति। अतः राजकुमारी अपि एवं साधारण स्त्रीव अत्र विहिता। कुतः प्रेष्य भावेन नामीय देवी शब्द क्षमा सती स्नानीय वस्त्रक्रियया पत्रोर्णम् उपयुज्यते। प्रेष्यः सेवकः, इयं देवी शब्द क्षमा, देवी शब्द योग्या एव प्रेष्य भावेन दृष्टा। केवलं काचित् स्त्री अत्र आश्रयाय आगता इति तथा दृष्टा। इदं कथं वर्तते इति चेत् पत्रोर्णं कौशेय वस्त्रं सिल्कन् क्लोत् पत्रोर्णं स्नानीय वस्त्रक्रियया तत्र स्नानानन्तरं जलस्य निर्गमनाय यद् वस्त्रम् उपयुज्यते तद्वत् पत्रोर्णम् उपयुक्तम्। इयं देवी शब्दस्य योग्या इयं मालविका, किन्तु सा एवं दृष्टा अस्माभिः। धारिणी वदति भगवती त्वया अभिजनवतीं मालविकाम् अनाचक्षाणया असाम्प्रतं कृतम्। त्वं जानासि स्म इयं मालविका राजकुमारी। त्वं एनं दृष्ट्वा मालविका इति ज्ञात्वा अपि किमर्थम् इयं राजकुमारी इति मह्यं न उक्तवती? असाम्प्रतं कृतम्, अयोग्यं कृतम्, मह्यं त्वया वक्तव्यमासीत्, किमर्थं न उक्तवती इति पृच्छति धारिणी। शान्तं पातु, केनचित् कारणेन खलु मया नैर्गृह्यम् आगतम्। एवं किमर्थम् अहं कृतवती इति चेत् तत्र एकं कारणं वर्तते। निष्कारणं मया तथा कारणमासीत्, अतः अहं न उक्तवती। किमिव तत् कारणं? कारणं वर्तते। किं कारणं? राजा वदति यदि वक्तव्यं कथ्यताम्, वक्तव्यं वक्तुमर्हम्, यदि वक्तुमर्हं तर्हि कथ्यताम्। इयं पितरि जीवति केनापि देवयात्रागतेन सिद्धादेशकेन साधुना मत्समक्षं समादिष्टा। पूर्वम् इयं यदा बालिका आसीत् अस्याः पिता अपि जीवति स्म, तदा अस्माकं देशम् एकः सिद्धादेशकः आगतः। यः भविष्यमपि जानाति तादृशः सिद्धादेशकः आगतः। तेन साधुना मत्समक्षं मम प्रत्यक्षमेव इयं मालविका समादिष्टा उक्तवती। इयम् उक्ता किमिति संवत्सरमात्रम् इयं प्रेष्यभावम् अनुभूय ततः सदृशभर्तृगामिनी भविष्यति। एकवर्षपर्यन्तम् इयं केवलं सेवकरूपेण स्थित्वा सामान्यस्त्रीरूपेण स्थित्वा तदनन्तरं योग्यभर्तृगामिनी भविष्यति इति सिद्धादेशकेन उक्तम्। अत्र धारिण्याः प्रेष्यभावेन स्थिता, तस्मात् युज्यते एव एकवर्षपर्यन्तं गच्छतु, ततः इयं सदृशभर्तृगामिनी भविष्यति, अग्निमित्रस्य पत्नी भविष्यति इति ज्ञात्वा मया तूष्णीं स्थितम्। अहं किमपि न उक्तवती। तमेनम् अवश्यं भावेनम् आदेशम् अस्याः त्वत्पादशुश्रूषया परिणमन्तम् अपेक्ष्य कालप्रतीक्षया, प्रतीक्षार्थं कालः आगच्छतु, योग्यः कालः आगच्छतु, कालप्रतीक्षया मया साधु कृतम् इति पश्यामि। मया असाम्प्रतं किमपि न कृतं, साम्प्रतमेव कृतम्। युक्ता प्रतीक्षा इति
राजा वदति युक्तापति तदा कंचुकी प्रविशति देव कथान्तरेण अन्तरितम् भवन्तः एकस्यां कथायां लग्नाः किन्तु अन्या कथान्तरं प्रविशति अमात्यः विज्ञापयति विदर्भगतम् अनुष्ठेयम् अवधारितम् अस्मात् राज्ञा उक्तं वीरसेनः तत्र गच्छतु तं विदर्भराजं पराभूय वशीकरोतु तत् अस्माभिः कृतम् देवस्य तावत् अभिप्रायं श्रोतुम् इच्छामि इदानीं तत्र किं कर्तव्यं माधवसेनः इति एकः यज्ञसेनः इति एकः इति द्वौ भ्रातरौ मालविकायाः भ्रातरौ तत्र वर्तेते तत्र किं कर्तव्यम् इति श्रोतुम् इच्छामि इति अमात्यः वदति मौद्गल्य तत्र भवतोः यज्ञसेन माधवसेनयोः द्वैराज्यम् इदानीम् अवस्थापयितुं कामोऽस्मि द्वौ भ्रातरौ स्तः अतः द्वैराज्यम् एकस्य एकः भागः एकं राज्यम् अन्यस्य अन्यः भागः अन्यस्य भवति इति कृत्वा द्वैराज्यं कर्तुमिच्छामि तौ पृथग्वरदाकूले शिष्टाम् उत्तरदक्षिणे नक्तं दिवं विभज्योभौ शीतोष्णकिरणाविवा वरदा नदी वहति वरदायाः कूले तटे उत्तरदक्षिणे तटे तौ पृथक् शिष्टाम् शिष्टाम् इति क्रियापदम् शास्तु शिष्टात् शिष्टां शासतु द्विवचनं शिष्टाम् तौ शिष्टां तौ शासनं कुरुताम् एकः उत्तरकूलं शास्तु अन्यः दक्षिणकूलं शास्तु शीतोष्णकिरणौ नक्तं दिवं विभज्य यथा कुरुतः शीतकिरणः चन्द्रः उष्णकिरणः सूर्यः दिवा सूर्यः शास्ति नक्तं रात्रौ चन्द्रः शास्ति तथा एतौ द्वौ भागौ शिष्टां देव एवम् अमात्यपरिषदे निवेदयामि अंगुल्या अनुमन्यते गच्छ तथा कुरु निष्क्रान्तः कंचुकी प्रथमा शिल्पकारिका वदति भर्तृतारिके दृष्ट्या भर्तृतारकः अर्धराज्ये प्रतिष्ठां गमयिष्यति तव प्रियः माधवसेनः अर्धराज्यं प्राप्नोति एतत् तावत् बहु मन्तव्यम् यज्जीवितसंशयान् मुक्तः सः शत्रुवशं गतः जीविष्यति वा न वा मम भ्राता इति मम चिन्ता आसीत् जीवितसंशयात् मुक्तः एतदेव बहु मन्तव्यम् कंचुकी पुनः प्रविश्य वदति विजेतां देव अमात्यो विज्ञापयति कल्याणी देवस्य बुद्धिः मन्त्रिपरिषदोपि एतदेव दर्शनम् मन्त्रिपरिषदपि एवमेव निर्णयं कृतवती द्वयोः राज्यस्य भागद्वयम् इति तदेव राज्ञापि कृतं द्विधा विभक्तां श्रियमुत्वहन्तौ स्फुरं तथाश्वाविव सप्रहि तौ स्थास्यतः ते नृपतेर्विदेशे परस्पर आग्रह निर्विकारौ द्वावपि तव अधिकारे भविष्यतः एकं भागं माधवसेनः शास्त्री अपरं भागं यज्ञसेनः शास्त्री किन्तु द्वावपि अग्निमित्रस्य आज्ञाधारकौ भविष्यति अतः परस्पर अवग्रहः नास्ति परस्पर कलहः न भविष्यति उभयोरपि अधिकारी उपरि वर्तते तस्मात्
तेन हि मन्त्रिपरिषदं ब्रूहि सेनान्ये वीरसेनाय लेख्यताम् एवं क्रियताम् एवं लेखः प्रेष्यताम् यदा ज्ञापयति निष्क्रम्य सभ्रातृकं लेखं गृहीत्वा पुनः प्रविष्ट अनुष्ठिता प्रभोराज्ञा अयं देवस्य सेनापतेः पुष्यमित्रस्य सकाशात् सोत्तरीयप्राभृतको लेखः प्राप्तः अग्निमित्रस्य सेनापतिः पुष्यमित्रः वस्तुतः तस्य पिता किन्तु सेनापतिस्थाने वर्तते तस्य सकाशात् सोत्तरीयप्राभृतकः लेखः प्राप्तः उत्तरीयं वस्त्रम् एवं प्राभृतकं उपायनरूपेण आगतं तत्सर्वम् आगतं प्रत्यक्षीकरोतु एनं देवः एनं लेखं प्रत्यक्षीकरोतु परिजनः नाट्येन उद्घाटयति धारिणी अहो ततोमुखमेव नो हृदयं मम हृदयं तत्रैव वर्तते मम पुत्रस्य किं जातमिति श्रोष्यामि तावत् गुरुजनस्य कुशलानन्तरं पुत्रस्य वसुमित्रस्य वृत्तान्तम् अति घोरे खलु मे पुत्रकः सेनापतिः नियुक्तः तत्र तादृश भारं वहति मम पुत्रः तरुणोऽपि इति उपविश्य लेखं गृहीत्वा राजा वाचयति स्वस्ति यज्ञशरणात् सेनापतिः पुष्यमित्रः वैदिशस्थं पुत्रम् आयुष्मन्तम् अग्निमित्रं स्नेहात् परिष्वज्य इदम् अनुदर्शयति विदितमस्तु योऽसौ राजयज्ञदीक्षितेन मया राजपुत्रशतपरिवृतं वसुमित्रं गोप्तारम् आदिश्य वत्सर उपावर्तनीयः अश्वमेधयागे अयं नियमः वत्सरः नाम वर्षम् एकवर्षपर्यन्तम् अश्वः यथेच्छं चरति यं कमपि देशं गच्छति वत्सरानन्तरम् उपावर्तनीयः सः आनेतव्यः वत्सर उपावर्तनीयो निरर्गलः तुरङ्गः विसृष्टः सः सिन्धोः दक्षिणरोधसी सिन्धुनद्याः दक्षिणरोधसी अथवा समुद्रस्य दक्षिणरोधसी चरन् अश्वानीकेन यवनेन प्राप्तः यवनः यवनराजा तदानीं यवनाः उत्तम भागं शासति स्म यवनराजेन अयम् अश्वः बद्धः ततः उभयोः सेनयोः महान् आसीत् सम्मर्दः अस्य वसुमित्रस्य सेना अश्वं रक्षितुमिच्छति यवनस्य सेना अश्वं नेतुमिच्छति इति कृत्वा द्वयोः सम्मर्दः जातः कला युद्धं जातं धारिणी कागतिः मम पुत्रस्य इति विषादं नाटयति राजा कथम् ईदृशं समरं संवृत्तं पुनः वाचयति ततः परान् पराजित्य वसुमित्रेण धन्विना प्रसह्य क्रियमाणो मे वाजिराजो निवर्तितः ततः धन्विना वसुमित्रेण धनुः गृहीत्वा युद्धं कृतवान् परान् पराजित्य तान् यवनान् अभिभूय तैः प्रसह्य बलात्कारेण क्रियमाणः मे वाजिराजः निवर्तितः पुनरानीतः अनेन आश्वस्तं मे हृदयं विफलति दारिणी पुनः वाचयति सोऽहम् इदानीम् अंशुमतेव सगरः पौत्रेण प्रत्याहृताश्वः यक्ष्ये पूर्वां कथां स्मरतु सगरः अश्वमेधं करोति स्म तस्य पुत्राः सर्वे कपिलेन दग्धाः पौत्रः अंशुमान् तत्र गत्वा पुनः
अश्वम् आनीतवान् सगरः यज्ञं पूरितवान्। अतः अंशुमतेव सगरः पौत्रेण प्रत्याहताश्वः यक्ष्ये यज्ञं करिष्यामि। तदिदानीम् अकालहीनं विगतरोषचेतसा भवता वधूजनेन सह यज्ञसेवनाय आगन्तव्यम्। इदानीं भार्याभिः सह भवता अत्र आगन्तव्यं यज्ञं द्रष्टुम् अहं यज्ञं करिष्यामि। राजा वदति अनुगृहीतोऽस्मि। दिष्ट्या पुत्रविजयेन दम्पती वर्धेते। दम्पत्योः अन्यत् किम् अपेक्षितं? पुत्रः विजयताम् इत्येव। विदूषकः वदति भर्त्रासि वीरपत्नीनां श्लाघ्यायां स्थापिता तुरी वीरसूरिति शब्दोऽयं तनया त्वाम् उपस्थितः। तव पत्या तत्र वीरपत्नी इति नाम दत्तं दारिण्यम्। अग्निमित्रः वीरः इति। इदानीं वसुमित्रः अपि तादृशः वीरः इति कृत्वा वीरसूः वीरपुत्रा इति नामपि त्वाम् उपस्थितम्। भवती परितुष्टोऽस्मि यत् पितरम् अनुजातो वत्सकः ननु कलभेन यूथपतेः अनुकृतं कलभात् करिशावतः। करिणः चेष्टा कलभेनापि क्रियते। नैतावता वीरजृम्भितेन चित्तस्य नो विस्मयमादनाति यस्यां प्रदर्श्य प्रभवन् त्वमुच्चैः अग्नेरपां तत्त्वति भूरुजन्म। यथा इदानीम् अनेन राजपुत्रेण एवं शत्रवः पराजिताः इति कृत्वा अस्माकम् आश्चर्यं किमपि नास्ति। यस्मात् तस्य पिता त्वं तादृशः वीरः एव, अतः वीरस्य वीरपुत्रः इति आश्चर्यं किमपि नास्ति। मोद्गल्य यज्ञसेनशालं पुनरीकृत्य मुच्यन्तां सर्वे बन्धनस्थाः। तमेकं परिहाय अन्ये बन्धनस्थाः सर्वेपि मुच्यन्ताम्। एतादृश सन्तोषसन्दर्भे बद्धानां सर्वेषामपि विमोचनं भवति। धारिणी वदति जयसेने गच्छ इरावती प्रमुखेभ्यः अन्तःपुरेभ्यः पुत्रस्य विजयवृत्तान्तं निवेदय। सर्वेभ्यः तथा इति सा वदति। आगच्छति। ये तावत् इयमस्मि यन्मया अशोकदोहदनियोगे मालविकायै प्रतिज्ञातं तदस्याः अभिजनं च निवेद्य मम वचनेन इरावतीम् अनुनय त्वया अहं सत्यात् न विभ्रंशयितव्या। प्रतिज्ञा कृता। इयं मालविका यदा पादाघातं करोति तदा अशोकः पुष्प्यति चेत् तस्याः अभिलाषं पूरयिष्यामि। तद्विषये इरावती विघ्नं न करोतु इति विज्ञापयामि। सा गत्वा पुनः आगच्छति। भटिनी पुत्रविजयनिमित्तेन परितोषेण अन्तःपुराणाम् आभरणानां मञ्जूषास्ति संवृत्तम्। दारिण्याः पुत्रः वसुमित्रः एवं विजयं प्राप्तवान् इति एषा उक्तवती खलु। अतः सर्वाः राज्ञः इरावती प्रभृतयः सर्वाः राज्ञः अतीव सन्तुष्टाः। यदा सन्तोषः भवति तदा एकैकम् आभरणं विमोच्य ददति। अहं तादृशानाम् आभरणानां मञ्जूषा पेटिका संवृत्ता तावन्ति आभरणानि मया लब्धानि इति वदति। किमत्र आश्चर्यं? ननु साधारणः खलु तासां मम च अयम् अभ्युदयः। वसुमित्रस्य अभ्युदयः भवति चेत् सर्वासां सन्तोषः भवत्येव। तृतीयः वदति भट्टिनी इरावती पुनः विज्ञापयति सदृशं देव्याः प्रभवन्त्याः तव वचनं संकल्पितं न युज्यते अन्यथा कर्तुं। पूर्वं संकल्पितं तथा वचनं दत्तं
तथैव भवतु। भगवती त्वया अनुमता इच्छामि आर्यसुमतिना प्रथम संकल्पितां मालविकाम् आर्यपुत्रकाय प्रतिपादयितुम्। भ्रात्रा सुमतिना तदर्थमेव मालविका अत्र आनीता, अग्निमित्राय अर्पणीया। अतः तथा अहमेव इदानीम् अर्पयामि, तव अनुमतिः अपेक्षिता। इदानीमपि त्वमस्याः प्रभवसि। त्वं मालविकायाः विषये पूर्णतया प्रभुरिव, अतः तथा कर्तुम् अर्हसि। मालविकां हस्ते गृहीत्वा इदम् आर्यपुत्रः प्रतिनिवेदनानुरूपं पारितोषकं प्रतीच्छतु। मम पुत्रस्य वसुमित्रस्य जयस्य विषये वार्ता दत्ता खलु, अतः मम महान् सन्तोषः सञ्जातः। अतः एतादृशप्रियं त्वया निवेदितं, तत् प्रतिफलत्वेन पारितोषिकं दास्यामि, मालविकारूपं। तत् प्रतीच्छतु, स्वीकरोतु। किन्तु राजा शुद्धत्वेन न गच्छति, जोषं तिष्ठति। किम् अवधीरयति माम् आर्यपुत्रः? मया यदुक्तं तद्विषये अवज्ञां करोति किम्, अवधीर्णां करोति किम्? तत्र आसक्तिर्नास्ति वा? विदूषकः वदति, भवते एषः लोकव्यवहारः, सर्वो नववरो लज्जातुरो भवति। लज्जया एव तिष्ठति। राजा विदूषकम् अवेक्षते। तदा विदूषकः वदति, अथ देव्यैव कृतात्मनिर्विशेषां दत्तदेवीशब्दां मालविकाम् अत्र भवान् प्रतिगृहीतुम्। प्रथमं धारिण्या मालविकायै देवी शब्दः दातव्यः। महिषी केवलं काञ्चित् ग्रहण इति न, अपितु एतस्यै राज्ञी शब्दः दातव्यः, देवी इति शब्दः दातव्यः। तथा दत्वा तदनन्तरं दीयते चेत् सः अङ्गीकरोति, नान्यथा। एतस्याः राजदारिकायाः अभिजनेनैव दत्तो देवी शब्दः। किं पुनरुक्तेन? स्वयं राजवंशे जाता राजकुमारी, अतः तस्याः स्वभावतः एव देवी शब्दः वर्तते। मया दीयमानेन देवी शब्देन पुनरुक्तेन किं प्रयोजनम्? मामैवं परिव्राजका एवं न, त्वया एतत् कर्तव्यम्। Officially it has to be recognized. अप्याकरसमुत्पन्नो रत्नजाति पुरस्कृतः जातरूपेण कल्याणी मुनिः संयोगमर्हति। यद्यपि उत्तमायां खनौ उत्पन्नं रत्नं, तथापि तस्य शोभा कदा भवति इति चेत् जातरूपेण, जातरूपं नाम सुवर्णं, सुवर्णस्य मध्ये यदा रत्नम् आगच्छति तदानीं तस्य गौरवम्। एवं भवत्या अस्यै देवी शब्दः दातव्यः। तदनन्तरम् अग्निमित्रः तां स्वीकरिष्यति। वर्षयतु भगवती। अभ्युदयकथया प्रथमं मया न लक्षितम्। जयसेने गच्छ तावत् कौशेयपत्रोर्णयुगलं वरया। आदर्श देवी शब्ददानाय कौशेयं सिल्क् इति कथ्यते, कोशेभ्यः उत्पन्नं, तस्मात् कौशेयम्। कौशेयपत्रोर्णयुगलम् आनयन् उपनयन् प्रतिहारे देवी आज्ञापयति, गत्वा आनयति देवी एतत्।
मालविकाम् अवगुण्ठनवतीं कृत्वा आर्यपुत्र इदानीम् इमां प्रतीच्छतु त्वच्छासनं प्रति अनुत्तरा वयं यदा त्वं शासनं करोषि अहं किं कर्तुं शक्नोमि मया पालनीयमेव प्रतिगृहीतं मालविकां राज्ञो वामपार्श्वे निवेशय पत्न्याः लक्ष्मणः दक्षिणपार्श्वे भवति रामः मध्ये भवति वामपार्श्वे सीता तथा पत्न्याः स्थानं गच्छति वामपार्श्वे निवेशयति अनन्तरं प्रतिगृहीता इति परिव्राजिकायाः अपि इदानीं मनसः समाधानम् अहो देव्याः अनुकूलता जयतु घटिनी मालविकां धारिणी स्वपरिजनान् अवलोकयति इदानीं मालविकायै राज्ञी स्थानं दत्तम् अतः सर्वाभिरपि तथैव व्यवहर्तव्यम् जयतु भट्टिनी इति परिजनः सर्वः वदति धारिणी परिव्राजिकां निरीक्षते नैतत् चित्रं त्वयि त्वयि धारिण्याम् एतत् चित्रं न तव एतादृशः उन्नतः गुणः वर्तते प्रतिपक्षेणापि पतिं सेवन्ते भर्तृवत्सलाः साध्याः अन्यसरितामपि शतं समुद्रगाः प्रापयन्ति नदी गंगा नदी गच्छति अन्यस्याः कस्याश्चित् अल्पसरितः अपि जलं तत्र मिलति तदपि जलं समुद्रं प्रापयति गंगा एवमेव त्वं सर्वमपि पतिं प्रापयसि निपुणिका वदति जयतु भर्ता इरावती विज्ञापयति यद् उपचारातिक्रमेण भर्त्रे अपराधः तत् स्वयमेव भर्तुरनुकूलं नाम मया आचरितं साम्प्रतं पूर्णमनोर्थेन भर्त्रा प्रसादमात्रेण सम्भावयितव्या मया यद्यपि अपराधं राज्ञः विरुद्धतया यद् कृतं तत् सर्वमपि अनुकूलमेव जातम् अतः इदानीम् अहं वर्षणीया पूर्णमनोर्थः भर्ता तस्मात् प्रसादमात्रेण सम्भावयितव्या निपुणिके अवश्यमस्याः सेवितम् आर्यपुत्रः ज्ञास्यति अनुगृहीता अस्ति देवा अमुना युक्तसम्बन्धेन चरितार्थं माधवसेनं सभाजयितुं गच्छामः माधवसेन बन्धनः मोचितः अधिकारे वर्तते तं सभाजयितुं गौरवेण आदरेण द्रष्टुं गच्छामः सम्मानयितुं गच्छामः भगवती संयुक्तमस्मान् परित्यज्य परिव्राजिका राजानम् उक्तवती तत्र गच्छामः माधवसेनं सम्भावितम् अस्मान् परित्यज्य गम्यते वा अस्मान् परित्यक्तुं न युक्तम् इति धारिणी वदति अहमपि आगच्छामि इति अभिप्रायः भगवती मदीयेष्वेव लेखेषु तत्र भवतः त्वाम् उद्दिश्य सभाजनाक्षराणि पादयिष्यामः तथा लेखयिष्यामः युवयोः स्नेहेन परमान् नयनजनः आर्यपुत्र किन्ते भूयोऽपि प्रियम् उपहरामि अग्निमित्रं प्रति वदति इदानीम् अन्यत् किम् इदानीम् अपेक्षितम् किम् अतः परमपि प्रियमस्ति लोके किम् इतः प्रियतरं किमस्ति तथापि सर्वेषु नाटकेषु भरतवाक्यम् इति अन्ते भवति तद्वाक्यं केवलं कथ्यते अन्यत् किमपि नास्ति त्वं मे प्रसादसुमुखी भव देवि नित्यम् एतावदेव हृदये प्रतिपालनीयम् आशास्य भीति विगम प्रभृति प्रजानां संपत्स्यते न खलु गोप्तरि नाग्निमित्रे आशास्यम् इति विगम प्रभृति ईतयः इति कथ्यते ईति बाधः
शलभाः खगाः अत्यासन्नाः राजानः एते ईतयः इति कथ्यन्ते। तादृश ईति भीतिः अग्निमित्रे शासति सति कथं भवन्ति? सः तत् न खलु गोप्तरि नाग्निमित्रे, अग्निमित्रे गोप्तरि सति न भवति इति कथं भवति? अवश्यं भवत्येव। अतः हे धारिणि त्वं मद्विषये सर्वदा सुमुखी भव, प्रसाद सुमुखी भव देवी। एतावदेव इति अर्थवाक्यं सर्वे गायन्ति। अतः इदं मालविकाग्निमित्रं नाम नाटकं पूर्णतया अस्माभिः श्रुतं। कालिदासस्य काव्यत्वात् यद्यपि विषयः अतीव साधारणः तथापि तस्य वचो वैदग्ध्यं सर्वत्र प्रस्तुतमेव दृश्यते, प्रत्यक्षमेव दृश्यते। अतः इदमपि नाटकं समीचीनम् इति भावयित्वा वन्दनं ददामि।